सभो मृत्युं सर्वं विस्मृत्वां चतुष्टदशाङ्गुलम् पुरुष एवेदखं सर्वं यद्भूतं यत्सभाव्यम् उतामृतत्वा शेषानु यदन्नेनातिरोहति एतावानस्य महिमा तु ज्ञायांस पुरुषः पादोऽस्य अत्यादित्यपश्चाद्भूमिमथो पुरः दशमादजना सर्वभूतञ्चः सामस्यां शीतिं बाहुतिनुपादाउच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः घृतः घोरो तद्वैश्यः पदभ्याग्नो शूद्रो अजायतम् चंद्रमा मनसो जातो चक्षुः सूर्यो अजायत श्रोत्रादवायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरित्यग्नो शेष्णोभ्योः समवर्तत तद्भ्यां भूमिर्धीसः श्रोत्रां तथा लोकाम् आकल्पयन्नं जडपुरुषं हविका वेदज्ञोन्नता वसन्तोषाशीदार्यग्रीष्मयुग्मा शरद्धभिः सप्तशियासन्नपरिधः सप्तः सप्तसमेधः श्रुतः देवान अवध्नं पुरुषं वसुमम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्मा विप्रथमान्यासन्नं देहनाकं महिमानहं सचन्द्रचत्रपूर्वे साध्यः पृथिवी शान्तिरापः शान्तिरोखदायाः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति